लोगस्स उज्जूयगरे धम्मतीर्थयरे जिने अर्हन्ते कित्त इस्सं चौवीसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमयीं च पौमप्पहं सुपासं ऋणं च चन्दप्पहं वन्दे सुविहिं च पुप्पदन्तं सीयलसिज्जं सवासुपूज्यं च विमलमणन्तं च जिनं धम्मं सन्तिं च वन्दामि कन्थुम् अरं च मल्लिं वन्दे मणिसुव्वयं नमिजिनं च वन्दामि रिट्ठनेमिं पासं तः वर्धमानं च एवं मयि अभिधुवा विभूयरयमला पहीनजरमरणा चौवीसंपि जिनवरा तिथयरा मे पसीयन्तु कित्तियवन्द्यमये जे लोगस्स उत्तमा सिद्धा आरोग्यभोहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयिच्येषु अहियं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु लोगस्स उज्जूयगरे धम्मतीर्थयरे जिने अर्हन्ते कित्त इस्सं चौवीसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमयीं च पौमप्पहं सुपासं ऋणं च चन्दप्पहं वन्दे सुविहिं च पुप्पदन्तं सीयलसिज्जं सवासुपूज्यं च विमलमणन्तं च जिनं धम्मं सन्तिं च वन्दामि कन्थुम् अरं च मल्लिं वन्दे मणिसुव्वयं नमिजिनं च वन्दामि रिट्ठनेमिं पासं तः वर्धमानं च एवं मयि अभिधुवा विभूयरयमला पहीनजरमरणा चौवीसंपि जिनवरा तिथयरा मे पसीयन्तु कित्तियवन्द्यमये जे लोगस्स उत्तमा सिद्धा आरोग्यभोहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयिच्येषु अहियं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु लोगस्स उज्जूयगरे धम्मतीर्थयरे जिने अर्हन्ते कित्त इस्सं चौवीसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमयीं च पौमप्पहं सुपासं ऋणं च चन्दप्पहं वन्दे सुविहिं च पुप्पदन्तं सीयलसिज्जं सवासुपूज्यं च विमलमणन्तं च जिनं धम्मं सन्तिं च वन्दामि कन्थुम् अरं च मल्लिं वन्दे मणिसुव्वयं नमिजिनं च वन्दामि रिट्ठनेमिं पासं तः वर्धमानं च एवं मयि अभिधुवा विभूयरयमला पहीनजरमरणा चौवीसंपि जिनवरा तिथयरा मे पसीयन्तु कित्तियवन्द्यमये जे लोगस्स उत्तमा सिद्धा आरोग्यभोहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयिच्येषु अहियं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु लोगस्स उज्जूयगरे धम्मतीर्थयरे जिने अर्हन्ते कित्त इस्सं चौवीसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमयीं च पौमप्पहं सुपासं ऋणं च चन्दप्पहं वन्दे सुविहिं च पुप्पदन्तं सीयलसिज्जं सवासुपूज्यं च विमलमणन्तं च जिनं धम्मं सन्तिं च वन्दामि कन्थुम् अरं च मल्लिं वन्दे मणिसुव्वयं नमिजिनं च वन्दामि रिट्ठनेमिं पासं तः वर्धमानं च एवं मयि अभिधुवा विभूयरयमला पहीनजरमरणा चौवीसंपि जिनवरा तिथयरा मे पसीयन्तु कित्तियवन्द्यमये जे लोगस्स उत्तमा सिद्धा आरोग्यभोहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयिच्येषु अहियं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु लोगस्स उज्जूयगरे धम्मतीर्थयरे जिने अर्हन्ते कित्त इस्सं चौवीसंपि केवली उसभमजियं च वन्दे
सम्भवमभिनन्दनं च सुमयिं च पौमप्पहं सुपासं ऋणं च चन्दप्पहं वन्दे सुविहिं च पुप्पदन्तं श्रीयलसिज्जं सवासुपूज्यं च विमलमणन्तं च जिनं धम्मं सन्तिं च वन्दामि कुन्थुम् अरं च मल्लिं वन्दे मुनिसुव्वयं नमिजिनं च वन्दामि रिक्थनेमिं पासं तः वर्धमानं च एवं मयि अभिधुवा विहुय रयमलापहीन जरमरणा चौवीसं पिजिणवरा तिथयरा मे पसीयन्तु कित्तियवन्द्यमये जे लोकस्य उत्तमा सिद्धा आरोग्यभोहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयिच्येषु अय्यं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु लोकस्य उज्जूयकरे धम्मतीर्थयरे जिने अर्हन्ते कित्त इस्सं चौवीसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमयिं च पौमप्पहं सुपासं ऋणं च चन्दप्पहं वन्दे सुविहिं च पुप्पदन्तं श्रीयलसिज्जं सवासुपूज्यं च विमलमणन्तं च जिनं धम्मं सन्तिं च वन्दामि कुन्थुम् अरं च मल्लिं वन्दे मुनिसुव्वयं नमिजिनं च वन्दामि रिक्थनेमिं पासं तः वर्धमानं च एवं मयि अभिधुवा विहुय रयमलापहीन जरमरणा चौवीसं पिजिणवरा तिथयरा मे पसीयन्तु कित्तियवन्द्यमये जे लोकस्य उत्तमा सिद्धा आरोग्यभोहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयिच्येषु अय्यं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु लोकस्य उज्जूयकरे धम्मतीर्थयरे जिने अर्हन्ते कित्त इस्सं चौवीसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमयिं च पौमप्पहं सुपासं ऋणं च चन्दप्पहं वन्दे सुविहिं च पुप्पदन्तं श्रीयलसिज्जं सवासुपूज्यं च विमलमणन्तं च जिनं धम्मं सन्तिं च वन्दामि कुन्थुम् अरं च मल्लिं वन्दे मुनिसुव्वयं नमिजिनं च वन्दामि रिक्थनेमिं पासं तः वर्धमानं च एवं मयि अभिधुवा विहुय रयमलापहीन जरमरणा चौवीसं पिजिणवरा तिथयरा मे पसीयन्तु कित्तियवन्द्यमये जे लोकस्य उत्तमा सिद्धा आरोग्यभोहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयिच्येषु अय्यं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु लोकस्य उज्जूयकरे धम्मतीर्थयरे जिने अर्हन्ते कित्त इस्सं चौवीसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमयिं च पौमप्पहं सुपासं ऋणं च चन्दप्पहं वन्दे सुविहिं च पुप्पदन्तं श्रीयलसिज्जं सवासुपूज्यं च विमलमणन्तं च जिनं धम्मं सन्तिं च वन्दामि कुन्थुम् अरं च मल्लिं वन्दे मुनिसुव्वयं नमिजिनं च वन्दामि रिक्थनेमिं पासं तः वर्धमानं च एवं मयि अभिधुवा विहुय रयमलापहीन जरमरणा चौवीसं पिजिणवरा तिथयरा मे पसीयन्तु कित्तियवन्द्यमये जे लोकस्य उत्तमा सिद्धा आरोग्यभोहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयिच्येषु अय्यं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु लोकस्य उज्जूयकरे धम्मतीर्थयरे जिने अर्हन्ते कित्त इस्सं चौवीसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमयिं च पौमप्पहं सुपासं ऋणं च चन्दप्पहं वन्दे सुविहिं च पुप्पदन्तं
सीयलसिज्जं सवासुपूज्यं च विमलमनन्तं च जिनं धम्मं सन्तिं च वन्दामि कुन्थुम् अरं च मल्लिं वन्दे मुनिसुव्वयं नमिजिनं च वन्दामि रिक्थनेमिं पासं तः वर्धमानं च एवं मयि अभिधुवा विहुयरयमलापहीन जरमरणा चौवीसाम्पि जिनवरा तिथयरा मे पसीयन्तु कित्तियवन्द्यमये जे लोकस्य उत्तमा सिद्धा आरोग्यभूहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयिच्येषु अय्यं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु लोकस्य उज्जूयगरे धम्मतीर्थयरे जिने अर्हन्ते कित्त इस्सं चौवीसम्पि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमयीं च पौमप्पहं सुपासं ऋणं च चन्दप्पहं वन्दे सुविहिं च पुप्पदन्तं सीयलसिज्जं सवासुपूज्यं च विमलमनन्तं च जिनं धम्मं सन्तिं च वन्दामि कुन्थुम् अरं च मल्लिं वन्दे मुनिसुव्वयं नमिजिनं च वन्दामि रिक्थनेमिं पासं तः वर्धमानं च एवं मयि अभिधुवा विहुयरयमलापहीन जरमरणा चौवीसाम्पि जिनवरा तिथयरा मे पसीयन्तु कित्तियवन्द्यमये जे लोकस्य उत्तमा सिद्धा आरोग्यभूहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयिच्येषु अय्यं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु लोकस्य उज्जूयगरे धम्मतीर्थयरे जिने अर्हन्ते कित्त इस्सं चौवीसम्पि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमयीं च पौमप्पहं सुपासं ऋणं च चन्दप्पहं वन्दे सुविहिं च पुप्पदन्तं सीयलसिज्जं सवासुपूज्यं च विमलमनन्तं च जिनं धम्मं सन्तिं च वन्दामि कुन्थुम् अरं च मल्लिं वन्दे मुनिसुव्वयं नमिजिनं च वन्दामि रिक्थनेमिं पासं तः वर्धमानं च एवं मयि अभिधुवा विहुयरयमलापहीन जरमरणा चौवीसाम्पि जिनवरा तिथयरा मे पसीयन्तु कित्तियवन्द्यमये जे लोकस्य उत्तमा सिद्धा आरोग्यभूहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयिच्येषु अय्यं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु लोकस्य उज्जूयगरे धम्मतीर्थयरे जिने अर्हन्ते कित्त इस्सं चौवीसम्पि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमयीं च पौमप्पहं सुपासं ऋणं च चन्दप्पहं वन्दे सुविहिं च पुप्पदन्तं सीयलसिज्जं सवासुपूज्यं च विमलमनन्तं च जिनं धम्मं सन्तिं च वन्दामि कुन्थुम् अरं च मल्लिं वन्दे मुनिसुव्वयं नमिजिनं च वन्दामि रिक्थनेमिं पासं तः वर्धमानं च एवं मयि अभिधुवा विहुयरयमलापहीन जरमरणा चौवीसाम्पि जिनवरा तिथयरा मे पसीयन्तु कित्तियवन्द्यमये जे लोकस्य उत्तमा सिद्धा आरोग्यभूहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयिच्येषु अय्यं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु